भूरि दक्षिणः सोमकोमृतपः सोम पुरुजित्कुरु सत्तमः विनयोदयस्य च सन्धो दासारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोधिविरन्दात्मा महोदधिसयोऽन्तकः अजो महार्घः स्वाभाव्यो दिवामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्माभिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः शिवदस्मिदसाध्यक्ष महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुसेनकनकाङ्गनी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो विदकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वास्कण्डपरशुन्दारुणो जरिणप्रदः गिरिस्मृत्सर्वदुर्व्यासो वाचस्पतिरयो निजः भेषजं निजन् सन्न्यासकृच्छनश्चान्तो निष्ठा शान्तिपरायणम् सुहाङ्गः शान्तिदस्रष्टा कुमुदः कुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो